నారాయణీయం దశకం 21 మధ్యోద్భవే భువ ఇలావృతనామ్ని వర్షే గౌరీ ప్రధానవనితా జనమాత్రభాజీ సర్వేణ మంత్రనుతిభిः సముపాస్యమానం సంకర్షణాత్మకమధీశ్వర సంశ్రయే త్వాం భద్రాస్వనామక ఇలావృతపూర్వవర్షే भद्रस्रवोभिर्वृषिभिर्परिणूयमानं कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तं ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेकशुद्धा ज्ञानप्रदं नरहरिं भगवन् भवन्तं वर्षे प्रतीचि ललितात्मनिकेतुमाले लीला विशेषललितस्मितशोभनाङ्गं लक्ष्म्या प्रजापतिसुतैः च निषेव्यमाणं तस्याः प्रियाय धृतकामतनुं भजे त्वां रम्ये हृद्युदीचि खलु रम्यकनकनाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमाणं भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वय मौतराहम् आसीनमद्रिधृतिकर्मटकामटाङ्गं संसेवते पितृगणप्रवरोर्यमायं तं त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितं मन्त्रनुतिप्रभेदैः दंष्ट्राग्रगृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विनिध्यनुतयज्ञवराहमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुतिभिः समुपास्यमानः आकल्पकालमिह साधु जनाभिरक्षि नारायणो नरसखः परिपाहि भूमन् प्लाक्षे करूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्निः रूपं क्रौञ्चेम्बुरूपमदवायुमयं च शाखे त्वां ब्रह्मरूपमयि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभिरुडुप्रकरैर्ग्रहैः च पुच्छादिकेशवयवेष्वभिकल्प्यमानैः त्वं सिंसुमारवपुषा महतामुपास्यः सन्ध्यासुरुन्दिनरकं मम सिन्धुसायिन् पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजङ्गाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनादा श्रीहरये नमः। नारायण अखिल गुरो भगवन् नमस्ते। सर्वं श्रीकृष्णार्पणमस्तु।